ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ರಾಘವೇಂದ್ರ ಗುರುಗಳ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳುವವರ ಎಲ್ಲ ಷಡ್ವೈರಿಗಳು ನಾಶವಾಗುತ್ತವೆ ಉದಾಸೀನತೆ ಸಿಟ್ಟು ಕಡಿಮೆಯಾಗುತ್ತದೆ ದುಃಖ ನಾಶವಾಗುತ್ತದೆ ಸಕಲ ದೋಷಗಳು ನಾಶವಾಗುತ್ತವೆ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿಗಳ ಕಾಟ ದೂರವಾಗುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಗುರುವಾರ ಕೇಳಿದ್ರೆ ಮನೋಭೀಷ್ಟಗಳು ತುಂಬಾ ಬೇಗ ಈಡೇರುತ್ತವೆ ಈ ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ದುಷ್ಟಶಕ್ತಿಗಳನ್ನು ನಾಶ ಮಾಡುವ ಸರಳ ಉಪಾಯಗಳನ್ನು ತಿಳ್ಕೊಳ್ಳುವ ಮೊದಲನೇದು ಮನೆಯ ಎಲ್ಲ ಮೂಲೆಯಲ್ಲೂ ಸೂರ್ಯದೇವರ ಕಿರಣಗಳು ತಲುಪುವ ರೀತಿ ನೋಡಿಕೊಳ್ಳಿ ಎರಡನೇದು ಮನೆಯಲ್ಲಿ ನಿತ್ಯ ಮಂತ್ರವನ್ನು ಜಪಿಸಿ ಮಂತ್ರವನ್ನು ಗಟ್ಟಿಯಾಗಿ ಉಚ್ಚರಿಸಬೇಕು ನಿಮಗೆ ಮಂತ್ರ ಗಟ್ಟಿಯಾಗಿ ಉಚ್ಚರಿಸಲಾಗುವುದಿಲ್ಲದಿದ್ದರೆ ಮೊಬೈಲಲ್ಲಿ ಮಂತ್ರವನ್ನು ಚಲಾಯಿಸಿ ಬಿಟ್ಟು ಬಿಡಿ ಮೂರನೇದು ಮನೆಯನ್ನು ಸ್ವಚ್ಛವಾಗಿಟ್ಟಿರಿ ಹಾಗೂ ಮನೆಯಲ್ಲಿ ಜೇಡದ ಬಲೆಗಳು ಇರದೇ ಇರುವ ಹಾಗೆ ನೋಡ್ಕೊಳ್ಳಿ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ಮಾನಸಿಕ ತೊಂದರೆಯಾಗುತ್ತಿದ್ದರೆ ನರಸಿಂಹದೇವರ ಓಂ ವಜ್ರನಖಾಯ ನಮಃ ಅನ್ನುವ ಮಂತ್ರವನ್ನು ಪ್ರತಿದಿನ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಪ್ರದೋಷವನ್ನು ಯಾವ ತಿಥಿಯೆಂದು ಆಚರಿಸಲಾಗುತ್ತದೆ ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ತ್ರಯೋದಶಿ ತಿಥಿ ಎಂದು ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಎ ಜಿ ಎಚ್ ಎಚ್ ಎ ಎಎಸ್ ಜಿ ಎಚ್ ಎಚ್ ಜಿ ಜಿ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಗುರುವಾರ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಇದರಲ್ಲಿ ಯಾವುದು ಗುರುರಾಘವೇಂದ್ರರ ಹೆಸರು ಎ ಮಧ್ವಾಚಾರ್ಯರು ಬಿ ಅಪ್ಪಣ್ಣಾಚಾರ್ಯರು ಸಿ ಶಂಕರಾಚಾರ್ಯರು ಡಿ ಪರಿಮಳಾಚಾರ್ಯರು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಗುರುರಾಘವೇಂದ್ರ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ರಾಘವೇಂದ್ರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸವ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಕೌಂಠ್ಯ ಮುಖಾಯೇ ಚೇಂದ್ರಿಯೋದ್ಭವಾ ದೋಷಾಸ್ತೆ ನಾಶ ರಾಘವೇಂದ್ರ ಪ್ರಸಾದತಃ तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः चन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः <mí> तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः चन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकम्पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति या॑न्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति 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 राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमा यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय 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 चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय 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 चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति यान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकं पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः तन्द्राकम्पवचः कौण्ठ्यमुखाय चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्र